सर्वेभ्यो नमः। भवन्तः सर्वे प्रशिक्षकाः। ध्वनिः न आगच्छति? एवं भवन्तः सर्वे प्रशिक्षकाः इतः प्रशिक्षणाय क्षेत्रं गमिष्यन्ति। तो सर्वप्रथमे शिक्षणदृष्ट्या एव एका लघवी चर्चा भवतु। अत्र शिक्षकस्वरूपं तथा च शिक्षणविधिः एतयोः द्वयोः विषये अस्माकं चिन्तनं भवेत्। नव यदि कदाचित् भवन्तः संस्कृत भारती पूर्णकालिक प्रचारकं श्रीमान संजीव महोदयं श्रुतवन्तः स्युः तर्हि बहु सम्यक् एव प्राप्तवन्तः स्युः। आम्, ते शिक्षक स्वरूपं तथा वर्णयन्ति यत् मा पृच्छन्तु। आम्, अहम् आत्मजीवनं स्मरामि। तस्मिन् समये अहं शास्त्री प्रथम वर्षे आसम्। यदा अस्माकं प्रयागनगरे संजीव महोदयाः आगतवन्तः आसन्। एकः प्रचारकः एकवर्षतः प्रयासं कुर्वन् आसीत्, महोदय भवान् अपि चलतु, संस्कृत भारती संस्थातः सम्बद्धः भवतु। परन्तु अहं वदन् आसम् समयः नास्ति इति अहं संस्मरणं श्रावयन् अस्मि। एतदर्थं यतोहि शिक्षकः कथं भवेत्। एकवर्षतः एकः प्रचारकः मम पृष्ठे प्रायशः नोदयन् आसीत् यत् सम्बद्धः भवतु, संस्कृत भारतीतः सम्बद्धः भवतु। परन्तु मम मस्तिष्के कदाचिदपि एवं धारणा न आगता, यतोहि अहं नव्य व्याकरण विषयं स्वीकृत्य अध्ययनं कुर्वन् आसम्। प्रायशः वदन् आसम् समयः नास्ति। संयोगेन एकवर्षानन्तरं सः आगत्य उक्तवान्, एकः मम ज्येष्ठः आगच्छन् अस्ति, चलतु तं शृणोतु, कृपया चलतु। अहं चिन्तनं कृतवान्, एषः बहुकालतः प्रयासं कुर्वन् अस्ति, प्रायशः मम प्रकोष्ठम् आगच्छति, भोजनं करोति, मित्रवत् जातः अस्ति, अद्य तेन सह चलामि। चलो चलामि। बहु श्रद्धया पदप्रयोगः करणीयः। गतवान्, यदा संजीव महोदयं श्रुतवान् तदा मया अनुभूतं यत् एवं प्रकारेण मधुरेण अपि संस्कृतेन सम्भाषणं भवितुं शक्नोति वा। तदा एव तत्र संयोगः जातः। अतः शिक्षकः कथं भवेत् इति यदि भवन्तः तां श्रुतवन्तः स्युः तर्हि सम्यक् जानन्ति। न वा? श्रुतवन्तः सन्ति? यतोहि यदि अत्र प्रशिक्षणं प्रचलति तर्हि निश्चयेन एव श्रुतवन्तः स्युः, तत्र सन्देहः नास्ति। तो तद्वत् आत्मजीवनं कृत्वा एव अस्माकं क्रमः भवेत्, व्यवहारः भवेत्। शिक्षकः कथं भवतु इति अस्माकम् आदर्शभूतं ते जीवनं जीवन्तः सन्ति, तान् वयं पश्यामः। द्वितीयं पाठनविधिः। न तु अत्र भवन्तः किं करिष्यन्ति, किं पाठिष्यन्ति गत्वा? आम्, भाषा पाठनमस्ति। अब भाषायाः का परिभाषा? भासते अनया या सा भाषा इत्युक्ते यया आत्मानुभूतिः अन्येषां सम्मुखे सम्प्रेषणं भवति, आम् प्रकटीकरणं भवति, सा भाषा। तो भाषायाः प्राकृतिकः क्रमः कः अस्ति? अस्माकं समाजे
विश्वविद्यालयेषु वा विद्यालयेषु वा पाठनस्य द्विविधा व्यवस्था अस्ति। अद्यत्वे संस्कृत विद्यालयेषु का व्यवस्था अस्ति? संस्कृत भाषा अध्यापनस्य का व्यवस्था अस्ति अद्यत्वे? अनुवाद पद्धत्या, अनुवाद द्वारा। ये आंग्ल विद्यालयाः सन्ति, इत्युक्ते आंग्ल माध्यमेन यत्र बालकानाम् अध्ययनं भवति, किं तत्रपि अनुवाद माध्यमेन अध्यापन कार्यं भवति? किमर्थं न भवति? तथा तु नास्ति। ते किम् अस्माकं गृहीतः यः लघु बालः आंग्ल विद्यालयं गच्छति, सः आंग्लं जानाति वा? तर्हि आमां सत्यं। यस्याः भाषायाः स्वरूपनाशनम् इच्छन्ति, तस्याः भाषायाः अनुवाद माध्यमेन अध्यापन कार्यं कारयन्तु, भाषा स्वयमेव समाप्ता भविष्यति। तु इंग्लैंड देशे भाषा वैज्ञानिकाः प्रयोगं कृत्वा एतत् सुनिश्चितं कृतवन्तः यत् सहसा भारतवर्षे संस्कृत भाषायाः स्थगन आदेश माध्यमेन विरोधः भविष्यति। तु किं भवेत्? पाठन विधिः परिवर्तिता भवतु। शनैः शनैः भाषा स्वयमेव समाप्ता भविष्यति। आम्, शस्त्रेण कस्यचित् सहसा हत्या भवति, परन्तु षड्यंत्रेण शनैः शनैः हत्या भवति। आम्, शकुनी शस्त्रेण भीष्म पितामहं मारितवान् वा षड्यंत्रेण? यथा शकुनी पितामहं मारितवान्, तद्वत् संस्कृत भाषा उपरि प्रहारः कृतः। आम्, तद्वत् प्रहारः जातः अस्ति। भारतवर्षस्य सौभाग्यमस्ति यत् भवन्तः पुनः एतस्य सिंचन कार्यं कुर्वन्तः सन्ति। कस्य सिंचन कार्यं? संस्कृत भाषायाः प्राकृतिक पाठन विधेः सिंचनं। प्राकृतिक पाठन विधिः का भवति? आमां माध्यमेनैव यस्याः भाषायाः अध्यापन कार्यमस्ति, तया भाषया एव तस्याः पाठनम् इति प्राकृतिकः क्रमः। तत्रपि शैली द्विविधा भवति। प्रथमा शैली सरला प्राकृतिका, अपरा व्याकरण मिश्रिता। यथा अस्माकं गृहेषु लघवः बालाः भवन्ति, अशुद्ध प्रयोगं कुर्वन्ति। पिताजी आ रहा है न, तो तत्र कथं समाधानं करणीयं? भवन्तः प्रशिक्षकाः, तो कथं कः वदिष्यति? पिताजी आ रहा है, यदि कश्चन अस्माकं गृहबालः उक्तवान्, उच्चारितवान्, तो अत्र कथं संशोधनं भवेत्? कः प्रकारः? पिताजी आ रहे हैं इति वदतु वत्स। आ रहे हैं उचितं नास्ति न, एका विधि ऐसा। पिताजी आ रहे हैं इति वदतु। अपरः मार्गः
कः वदिष्यति? नैव नैव संशोधनं मात्र करणीयमस्ति। एकेन विधिना संशोधनम् अस्माभिः कृतं। माता वदिष्यति प्राकृतिक रूपेण पिताजी आ रहे हैं इति वदतु वत्स। अपरः मार्गः कः वदिष्यति? किम्? तो वक्तव्यं कथम् इति वदतु। का शैली? यदि कदाचित् वैयाकरणः बोधयिष्यति तर्हि कथं बोधयिष्यति? कथं? का शैली? न न न न चिन्तयन्तु, विचारयन्तु। अत्र यदि एतदेव वाक्यं वयं शुद्धं कुर्मः व्याकरणशैल्या तर्हि किं कथं पाठयामः, कथं बोधयामः? नावत् न न न आदरार्थे बहुवचनम् इति न्यायेन आदर सूचकः पिता शब्दः, अतः बहुवचनस्य क्रिया संयुक्ता भविष्यति। अतः पिताजी आ रहे हैं। स्पष्टम्? माता अपि बोधयति, व्याकरणाचार्यः अपि बोधयति। एकमेव पाठं पाठयति। पाठः तु एकः एव अस्ति खलु। कः पाठः? यत् अत्र अशुद्धिः जाता अस्ति, शुद्धता आवश्यकी। माता शैली अस्ति, पिताजी आ रहे हैं। वैयाकरणस्य शैली अस्ति आदरार्थे बहुवचनम्। एकवचनम् अस्ति पिता, तथापि बहुवचनस्य क्रिया भविष्यति, यतो हि आदरं दातव्यम् अस्ति। स्पष्टम्? तो प्राकृतिक रूपेण का शैली शोभना? पिताजी आ रहे हैं। ह्यः सायंकालीन सत्रे अस्माकं परमेश्वर्याः पाठयन्तः बोधयन्तः आसन्। प्रारंभिके काले अशुद्धिः न अवलोकनीया। प्रारंभिके काले प्रवाहिता आगच्छेत्, बहु चिन्तनं न भवेत् यत्र अत्र कः नियमः कार्यं करोति। यद्यपि नियमः तु कार्यं कुर्वन्नेव अस्ति न वा? यदा माता बोधयति प्राकृतिक रीत्या यत् पिताजी आ रहे हैं, तो शुद्धता काले सूत्रं तु कार्यं कुर्वन्नेव अस्ति खलु न? सूत्रं तु तद्वदेव कार्यं कुर्वन् अस्ति, परन्तु सूत्र विधिना अत्र बोधनं नास्ति न। तो ऐसा दुविधा शैली अध्यापन दृष्ट्या चिंतिता अस्ति। भवन्तः छात्राणां सम्मुखे भूत्वा माता यथा बोधयति तथा बालान् बोधयन्तु। तदर्थं कश्चन क्रमः सुनिश्चितः अस्ति। यत् प्रारंभिके स्तरे बालाः सहजेन सरलेन संस्कृतेन सम्भाषणं कुर्वन्तु, तदर्थं सर्वप्रथमे किं पाठनीयं, तदनन्तरं किं पाठनीयं, तदनन्तरं किं पाठनीयम्, एवं प्रकारेण कश्चन क्रमः कल्पितः अस्ति। केचन अस्माकं ज्येष्ठाः बहु विचारं कृत्वा तत् सुनिश्चितं कृतवन्तः सन्ति। अस्माकं सर्वेषां पार्श्वे प्रायशः शिक्षकाणां पार्श्वे भवति, तस्य नाम पाठबिन्दवः न वा? किं नाम? पाठबिन्दवः भवति। पाठबिन्दूनां मदर बेबी इति प्रोसेस् इति माध्यमेन, मदर बेबी प्रोसेस् इति माध्यमेन पाठनस्य कश्चन एकः क्रमः अपि प्रकल्पितः अस्ति। तो
प्रथमे बिंदु चयनम भवेत्। सर्वप्रथमे किम पाठनीयम अस्ति। प्रथम बिंदु कहा परिचयः। परिचय कः शब्दः अस्ति? प्रथमः शब्दः मम नाम नम। तो पाठन काले सर्वप्रथमे शिक्षकः तथा उपस्थापनं कुर्यात् येन वैदेशिकः अपि भवतु यः कदाचिदपि संस्कृतं न श्रुतवान् अस्ति, कदाचिदपि, तर्हि सः अपि आकर्षितः भवतु। भवतु नाम आकर्षितः न भवतु चेत् न्यूनातिन्यूनं श्रवणं तु तस्य सम्यक् रीत्या भवेत्। तो प्रथम चरणे शिक्षकः यदा उपस्थापनं कुर्यात् तदा उपस्थापने पदे पदे श्रद्धा भवेत्। श्रद्धा कथनस्य अभिप्रायः? श्रद्धा इत्युक्ते अत्र श्रद्धा इत्युक्ते आम् अत्र श्रद्धा इत्युक्ते किम्? आमामामा यदर्थम उच्चारणं चलति सः पूर्ण रूपेण जानीयात्। श्रद्धा नम। तो अत्र मम नाम अमुकः इति उच्चारणं किमर्थम्? कक्षायां शिक्षकः इति उच्चारणं किमर्थं करोति? किम् आत्मनाम बोधयितुम् इच्छति वा? किं परिचयं दातुम् इच्छति वा? नैव। शिक्षकः परिचय व्याजेन यथा कश्चन मीनग्राहकः भवति। मीनग्राहकः ज्ञातवन्तः? आमां तडागं गत्वा मीनां गृह्णाति। तो मीनग्रहणकाले सः एकं लघु यन्त्रं स्वीकरोति, तत्र किञ्चित् भोजनं योजयति। तो किं सः मीनग्राहकः तं भोजनार्थं गच्छति वा? किमर्थं गच्छति? तो भोजनं किमर्थं भोजयति? येन मीनाः आकर्षितो भूत्वा उत्पतन्तु। उत्पतन्तु फसना। आमाम् एतदर्थं सः मीनानां कृते भोजनं न ददाति, अपितु मीनाः आपतिताः भवन्तु अतः किञ्चित् योजयति। यथा सः भोजन व्याजेन तान् गृह्णाति तदवत् आत्मनाम व्याजेन तेषां नाम व्याजेन तान् षष्ठी विभक्तिं पाठयामः। विषयः एषः भवति। विषयः भवति तेषां बोधनं पाठनं संस्कृत भाषा माध्यमेन ते आत्मपरिचय दाने समर्थाः भवन्तु। विषयः तु एषः खलु, उद्देश्यं तु एतद्। नाम तु व्याजः, अतः पदे पदे श्रद्धा भवेत्। यतोहि केवलं नाम वक्तव्यं नास्ति, अपितु ते अपरिचिताः बालकाः सहजेन आकर्षितो भूत्वा संस्कृत भाषा माध्यमेन परिचय दाने समर्थाः भवन्तु इति उद्देश्यम्। तो उपस्थापन काले पदे पदे श्रद्धा भवेत् प्रथम चरणे। द्वितीय चरणे नैव। शिक्षकः एकवारमेव तु न उच्चारणं करोति खलु। शिक्षकः न्यूनातिन्यूनं त्रिवारम् उच्चारणं कुर्यात्। न्यूनातिन्यूनं यदि अधिकम् आवश्यकम् अस्ति चेत् अधिकमपि उच्चारणं कर्तुं शक्नोति। यथा अस्माकम् एका भगिनी एषा अस्ति, अन्यत्र कुत्रचित् भवतः संलग्ना अथवा संलग्ना नास्ति।
एवं भूताः अपि बालकाः कक्षायां भवन्ति। आम्, यत् शिक्षकाः वदतु नाम सः जानीयात्, सः आगतवान् अस्ति, वदतु गच्छतु। एवं भूताः अपि केचन भवन्ति। तु तान् कथं नोदयामः? तान् बालान् बालिकाः वा कथं स्पर्शं कुर्मः? आम्, बारं यदि आवश्यकता आपतति तर्हि 4 वारं 5 वारं वा उच्चारणं भवेत्, उपस्थापनं भवेत्। तो प्रथम चक्रे पदे पदे श्रद्धा भवेत्, द्वितीय चक्रे वाक्ये श्रद्धा भवेत्। मम नाम अमुकः। स्पष्टम्? अनन्तरं यदा तृतीय चक्रे उच्चारणं कुर्वन्तु तदा कुत्र श्रद्धा आवश्यकी? तदा श्रद्धा कुत्र आवश्यकी? इतोपि केचन जनाः सन्ति किम् आत्मकार्ये संलग्नाः सन्ति। आमां, बहुविधाः जनाः सर्वदा सर्वत्र भवन्ति। मन्ये ये पृष्ठे सन्ति ते तु जानन्ति, न कश्चन अवलोकयति, परन्तु एषा भगिनी तु सम्मुखे भूत्वा एव सुखेन आत्मकार्ये निमग्ना। आम्, सुखेन आत्मकार्ये निमग्ना अस्ति। एकवारं चिन्तयन्तु भगिनी, भवती चिन्तयतु। अहमपि एकं लघु चलभालं मन्ये, दीर्घं तु नास्ति, लघु तु अस्ति एव। अत्र आगत्य यदि अहम् आत्मकार्यं करवाणि तर्हि कथं भवन्तः अनुभविष्यन्ति? भवतां कः अनुभवः भविष्यति? यदि अत्र भूत्वा अहं किञ्चित् आत्मकार्यं करवाणि तर्हि किं चिन्तनं करिष्यति? कः आगतवान् अस्ति? कमत्र आहूतवन्तः सन्ति? एवं प्रकारेण शिष्टाचारः नास्ति। मञ्चे भूत्वा एषः किं कुर्वन् अस्ति? एवं प्रकारेण मनसि किमपि आगच्छति वा? आगच्छति न वा? तर्हि आत्मनः प्रतिकूलानि परेषां न समाचरेत् इति तु भावः भवेत् हृदये खलु, न वा? इति अपि भवितुं शक्नोति यत् अत्र केचन जनाः मात्र एवमेव उद्देश्यं स्वीकृत्य आगतवन्तः सन्ति यत् भवतु नाम संस्कृतं जनाः जानन्तु वा न जानन्तु, वेतनं मिलिष्यति तावदेव इति उद्देश्यं स्वीकृत्य अपि केचन आगतवन्तः स्युः। ईश्वरः जानीयात् तेषां भावः। परन्तु न्यूनातिन्यूनं सम्मुखे तु नाटकं कुर्वन्तु, यत् मम इति उद्देश्यं नास्ति। सम्मुखे तु नाटकं करोतु, यत् मम इति उद्देश्यं नास्ति। श्रद्धया संस्कृत शिक्षकरूपेण आत्मविकासाय आगतवान् अस्मि वा? न्यूनातिन्यूनं नाटकं तु सम्यक् रीत्या भवेत्। भवतु नाम उद्देश्यं, यतो हि सर्वेषां प्रवृत्तिः भिन्ना एव। अत्र एकस्मिन् स्तोत्रे आगतमस्ति, शिवमहिम्न स्तोत्रे, रुचीनां वैचित्र्या। आमां, जनाः भिन्नं भिन्नम् एव कुर्वन्ति, भवतु नाम, परन्तु अस्माकं नाटकं तु सम्यक् रीत्या भवेत्। तेन लाभः, तेन कः लाभः? लोकहितः भवति। हाँ, भगवान् शिवः सतीम् इत्येव बोधितवान् आसीत्। भगवान् रामः रोदनं न करोति, रोदनस्य सम्यक् रीत्या नाटकं कुर्वन् अस्ति, रोदनं न कुर्वन् अस्ति। सः सर्वं जानाति, सर्वज्ञः एषः। सः तु मात्र रोदनस्य नाटकं कुर्वन् अस्ति। आम्, विषयः आगतः अस्ति तु एकं लघु विषयम् इतोपि स्पर्शयामि। ग्रामे अपि नौटंकी इति भवति, भवति न वा? भवति। रात्रौ ये जनाः नौटंकी इति कुर्वन्ति, तत्र भागं स्वीकुर्वन्ति। रात्रौ ते परिश्रमं कुर्वन्ति, परन्तु धनं कियत् मिलति? प्रायशः 2,000 1,000 वा, न वा?
एका बालिका अस्ति अस्माकं भारतवर्षस्य ऐश्वर्या राय, नाम जानन्ति? रोबोट इति पिक्चर अपि श्रुतवन्तः स्युः। तस्मिन् यदा सा अभिनयं कृतवती तस्मिन् चलचित्रे सा 80 कोटि रूप्यकाणि स्वीकृतवती। कथं? कदाचित् चिन्तनं कृतवन्तः किमर्थं सा एतावत् धनं स्वीकृतवती? जनाः सुखेन दत्तवन्तः अपि, किमर्थं? सा वास्तविकरूपेण नाटकं कृतवती न, वास्तविकरूपेण तादृशं नाटकं कृतवती येन जनाः दृष्ट्वा अनुभूतवन्तः एषा ऐश्वर्या राय न, एषा न। अमिताभ बच्चन विषये कः न जानाति? सर्वे जानन्ति। 400 कोटि रूप्यकाणि तस्य पार्श्वे, तस्याः भार्यायाः पार्श्वे इतोपि 300 कोटि रूप्यकाणि। परन्तु यदा सः बागवा मध्ये अभिनयं कृतवान् तदा ये दृष्टवन्तः सर्वेषां अश्रुपातः आसीत् वा न? किमर्थम्? सर्वे जानन्ति यत् सः दरिद्रः नास्ति, दीनः नास्ति, एतस्य पुत्राः तु भिन्नाः एव, एतस्य पुत्राः न सन्ति इति सर्वं सर्वे जानन्ति। तथापि रोदनं जातमासीत् वा न? किमर्थम्? यतोहि सः नाटकं सत्यवत् कृतवान्, वास्तविक रूपेण नाटकं कृतवान्। तो अहं भवतां सर्वेषां हृदि भावं तु न जानामि। किमर्थं भवन्तः अत्र आगतवन्तः सन्ति भवन्तः जानन्तु, अहं प्रष्टुमपि न इच्छामि। परन्तु न्यूनातिन्यूनं नाटकं तादृशं कुर्वन्तु यत् अत्र ये परिश्रमं कुर्वन्तः सन्ति ते आह्लादिताः भवन्तु, ते प्रफुल्लितो भूत्वा पाठयन्तु। न, सर्वे स्वस्वगृहं त्यक्त्वा आगतवन्तः सन्ति, सर्वेषां परिवारः, कश्चनपि बहिर्न गन्तुम् इच्छति। तथापि सर्वे अत्र आगत्य आदिनम् आरात्रौ पाठयन्तः सन्ति, सहयोगं कुर्वन्तः सन्ति, पठन्तः सन्ति भवन्तः सर्वे अपि। तु न्यूनातिन्यूनम् अत्र श्रद्धा अवश्यमेव भवेत्। पुनः क्रमे भवामः। अस्माकं तृतीये चरणे यदा शिक्षकः उच्चारणं कुर्यात् तर्हि श्रद्धा कुत्र भवेत्? यदा अध्यापनकाले उच्चारणं भवतु तदा श्रद्धा कुत्र भवेत्? प्रश्ने श्रद्धा भवेत्। मम नाम अमुकः कः इति उच्चारणे सति छात्राणां संज्ञानं भवतु यत् किमपि प्रष्टुकामः अस्ति एषः। प्रश्ने श्रद्धा भवेत्। प्रथमे पदे पदे श्रद्धा भवेत्, द्वितीय चरणे वाक्ये श्रद्धा भवेत्, तृतीय चरणे लिखित्वा स्वीकरोतु भगिनी, तृतीय चरणे प्रश्ने श्रद्धा भवेत् इति संपूर्ण उपस्थापनम्, संपूर्ण उपस्थापनम् इति। भवन्तः शिक्षकरूपेण अत्र आगताः सन्ति, पौनः पुण्येन वन्दनयोग्याः सन्ति। पूर्ण श्रद्धया यदि भवन्तः एतत् सर्वं स्वीकृत्य स्वक्षेत्रं गमिष्यन्ति तर्हि भवताम् आदरं भवतां छात्राः करिष्यन्ति। ते ईश्वरवत् आदरं करिष्यन्ति। यत् सामान्यं लक्ष्यमस्ति तत् अनायासेन आगमिष्यति न, यत् सामान्यं लक्ष्यमस्ति तद् तु अनायासेन आगच्छति एव न। यदि अहं जलम् इच्छामि तो चषकः तु अनायासेन एव आगच्छति वा न आगच्छति? चषकः तु आगमिष्यति एव खलु। अतः अस्माकं या प्राकृतिका विधि
प्राकृतिकः विधिः अस्ति अध्यापनस्य तस्य प्रथम सोपाने उपस्थापने त्रिविधम् उच्चारणं भवेत् न्यूनातिन्यूनम्। यदि शयन्तः बालकाः सन्ति तर्हि 4 वारं 5 वारं 6 वारं यावत् सः बालकः जागरूकः न भवति शिक्षकः तावत् प्रयासं कुर्यात्। आम्, यतोहि कश्चन कविः लिखितवान् अस्ति, बालक में शिक्षा प्रति मोह जगावत लाख यतन करके जो सह शिक्षकः। आम्, बालकेषु अध्यापने यः रुचिं सर्वप्रयत्नं कृत्वा करोति सः एव शिक्षकः, सः एव उत्तमः शिक्षकः। बालकः अध्ययने पूर्ण निमग्नः भवतु, तथा निमग्नः भवतु यथा चलचित्र अवलोकन काले बालकाः बालिकाः प्रचार काले गत्वा कार्यं कृत्वा पुनः आगत्य उपविशन्ति। स्मरन्ति न वा? यदा कश्चन किमपि नाटकम् आगच्छति, नाटके रुचिः यदा जागरिता भवति, तस्मिन्नेव समये कश्चन ज्येष्ठः किमपि आदेशं ददाति, तदा कथं प्रबन्धनं भवति? यदा प्रचारः आगच्छति तदा गत्वा ज्येष्ठ आदेशपालं कृत्वा पुनः आगच्छामः। एवं भवति खलु? किम् एतत् प्रबन्धनं माता पाठयति वा? कः पाठयति? स्वयमेव। माता न वदति यदि पुत्री प्रचारकाले भवती गत्वा कार्यं कृत्वा आगत्य पुनः अवलोकयतु। पुत्री स्वयमेव प्रबन्धनं करोति, कदा गत्वा कदा कार्यं कर्माणि येन मम त्यजनं न भवतु, येन मम नाटक त्यजनं न भवतु, तद्वत् सा स्वयमेव व्यवस्थां करोति। करोति न वा? एवं प्रकारेण यथा नाटके प्रीतिः भवति तो स्वयमेव प्रबन्धनं भवति, तथा प्रीतिः बालकेषु जागरिता भवतु शिक्षक व्यवहार कारणेन। यतोहि शिक्षकः न पठति, शिक्षकः तु मात्र प्रेरयति। पठन्ति तु बालकाः एव न वा? शिक्षकः तु मात्र प्रेरकः। अतः तादृशी प्रेरणा भवतु, तादृशी प्रेरणा भवतु येन सह प्रीतिपूर्वकं स्वयमेव अध्ययनं कुर्यात्। तादृशी प्रेरणा। अतः एव लिखितमस्ति, बालक में विद्या प्रति मोह लिखितमस्ति। बालक में विद्या प्रति मोह जगावत लाख यतन करके जो बालक में यहाँ बालके विद्या प्रति मोहं जागरयति, सर्व प्रयत्नं कृत्वा जागरयति, सः शिक्षकः। यः आरात्रौ अध्ययनं कृत्वा सिक्तवर्तिकावत्, सिक्तवर्तिका इत्युक्ते यथा सिक्तवर्तिकायाः कार्यं किम्? आत्मनाशनं कृत्वा प्रकाशं ददाति। सिक्तवर्तिका आत्मशरीरं शनैः शनैः समापयति, प्रकोष्ठं प्रकाशयति, स्थानं प्रकाशयति। यथा सिक्तवर्तिका आत्मशरीरं समापयन् प्रकोष्ठं प्रकाशयति, तदवतु शिक्षकः आरात्रौ पठित्वा केन विधिना उपस्थापनं भवतु चेत् छात्रः शीघ्रमेव ग्रहणं करिष्यति, सुयोग्यः भविष्यति। तथा शिक्षकः व्यवहरति, आचरति, व्यवहारं करोति।
यह वस्तुतः शिक्षकः भवति। हाँ, भवन्तः यदि आङ्ग्लभाषां पठितवन्तः स्युः तर्हि आङ्ग्लभाषायाः 11 कक्षायां कविताक्रमे तृतीये क्रमे एका कविता अस्ति, एकं पद्यम् अस्ति, तस्य नाम किमस्ति? के आङ्ग्लं पठितवन्तः सन्ति आङ्ग्लभाषाम्? इंटर इति मध्ये उत्तर मध्यमा प्रथम वर्षे इंटर इति 11 कक्षायाम् आङ्ग्लभाषां के पठितवन्तः सन्ति? तृतीयः पाठः अस्ति द ट्रू ब्यूटी। हाँ, लेखकः अस्ति थॉमस कैर्यू। सः लिखितवान् ट्रू ब्यूटी। तद्वदेव अत्र अस्ति सत् शिक्षकः, यथा तत्र सत् सुन्दरता तद्वत् अत्र सत् शिक्षकः। सत् शिक्षकः यः अस्ति सः सिक्थवर्तिकावत् जीवनं कृत्वा बालान् पाठयति। शिक्षक धर्मः, हाँ, शिक्षक धर्मः एषः नास्ति यद् भवतु नाम वेतनं तु आगच्छति एव, पठतु न पठतु, एषः शिक्षक धर्मः नास्ति। एवं भूताः ये शिक्षकाः सन्ति, ये वेतनं तु आहरन्तः सन्ति परन्तु पाठयन्तः न सन्ति, तेषामपि पुत्राः बालकाः नष्टाः भवन्ति। समाजम् अवलोकयन्तु। समाजे उदाहरणानि सन्ति, बहूनि उदाहरणानि सन्ति। हाँ, अतः अत्र भवन्तः प्रशिक्षकरूपेण आगतवन्तः सन्ति, तो कृपया मम निवेदनमस्ति तद्वत् जीवनं कुर्वन्तु। येन भवन्तं श्रुत्वा सम्पूर्ण समाजे भवतु नाम न, संपूर्ण समाजे न, परन्तु एकस्यां कक्षायां द्वित्राः बालकाः तु तादृशाः भवन्तु, ये गौरवेण वदन्तु यत् मम महोदयः एषः। आम्, ये बालाः गौरवेण वदन्तु, तदा भवतां श्रमः सफलः, वेतन ग्रहणं सफलम्। तेन धनेन भवन्तः यत्किमपि कार्यं करिष्यन्ति तदपि उत्तरोत्तर वृद्धिं प्राप्स्यते। आम्, नास्ति कश्चन संशयः। अतः उपस्थापने पदे पदे श्रद्धा, वाक्ये श्रद्धा, तृतीये क्रमे प्रश्ने श्रद्धा। तदनन्तरं किं करणीयम्? तदनन्तरम् अभ्यासः कारणीयः। शिक्षकः अभ्यासं कारयेत्। अभ्यासस्य किं स्वरूपम्? किम् अभ्यासे शिक्षकः बालान् पूर्णरूपेण त्यजेत् वा? भवन्तः अभ्यासं कुर्वन्तु, अहमपि गीतम्। अभ्यासे किं भवेत्? शिक्षकः कथम् अभ्यासं कारयेत्? भवन्तः अपि एंड्रॉइड स्वीकुर्वन्तु, अहमपि एवं भवेत्। आमामाम्, अभ्यासस्य स्वरूपमस्ति शिक्षकः छात्रान् प्रेरयेत्। यदि सुयोग्यः बालकः अस्ति तर्हि किञ्चित्, यदि बालकः किञ्चित् तादृशः तीव्रबुद्धियुक्तः नास्ति तर्हि पुनः पुनः प्रेरयेत्। मम नाम अमुकः, वत्स भवतः नाम किम्? आमां भवतः एव नाम, आं भवतः। एवं प्रकारेण यथा शक्यं तावत् प्रयत्नं सः कुर्यात्, येन सः बालकः यः रुचिं न स्वीकुर्वन् अस्ति सः अपि बदेत्, सः अपि बदेत्। तस्यापि तादृशं कौशलम् आगच्छतु। वा न्यूनातिन्यूनं सः सम्पूर्ण बालकानां मध्ये
प्रयोगे समर्थः तु भवतु एवं प्रकारेण प्रेरणा भवतु नाम तदनन्तरम् अभ्यास काले एव यदि मन्ये यथा अत्र कक्षायां बहवः जनाः सन्ति सर्वत्र इतः प्रभावः नास्ति नाम तु पृष्ठपर्यन्तं गच्छेत् पृष्ठपर्यन्तं गच्छेत् सर्वान् नोदयेत् भवान् वदतु भवान् एवं प्रकारेण अभ्यास काले शिक्षक सहयोगेन बालकाः प्रयोगं कुर्वन्तु अभ्यास कालस्य मूलमन्त्रं किमस्ति शिक्षक सहयोगेन बालकाः व्यवहारं कुर्वन्तु भवतु नाम पूर्ण सहयोगः वा भवतु नाम सांकेतिक सहयोगः बालकः सुयोग्यः अस्ति भवतः बालकः किञ्चित् मन्दबुद्धिः अस्ति पार्श्वे गत्वा मम नाम अमुकः भवतः नाम किम् एवं चिन्तनं नास्ति यत् अहं तु एकवारम् उपस्थापितवान् अस्मि इदानीम् उपस्थापनस्य आवश्यकता नास्ति यत्र कुत्रचित् आवश्यकता भवति तत्र तदवत् सहयोगं स्वीकृत्य अभ्यासं कारयामः तृतीये क्रमे पाठन विधौ तृतीये क्रमे आगच्छति प्रयोगः प्रथम क्रमे उपस्थापनम् द्वितीय क्रमे द्वितीय क्रमे अभ्यासः तृतीय क्रमे प्रयोगः प्रयोगे किं भवेत् तत्र प्रयोग काले शिक्षकः बहु व्यवधानं न कुर्यात् बालान् त्यजेत् प्रयोगं कुर्वन्तु परस्परं प्रयोगं कुर्वन्तु यतो हि उपस्थापन काले अभ्यास काले बालकाः अनुशासिताः भवन्ति अपि च जीव प्रकृतिः का अस्ति सामान्यतया जीव प्रकृतिः का सामान्य रीत्या जीवानां कः स्वभावः सामान्य रीत्या जीवाः स्वच्छन्दाः भवितुम् इच्छन्ति सर्वदा कश्चनपि अनुशासने न भवितुम् इच्छति एव न जीव स्वभावः किं भवन्तः सर्वदा पितुः अनुशासने भवितुं शक्नुवन्ति वा पितुः अनुशासने यदि न भवितुं शक्नुवन्ति तर्हि कथं शिक्षकानुशासने न तु प्रयोग काले शिक्षकः बालान् पूर्णरूपेण त्यजेत् परस्परं प्रयोगं कुर्वन्तु परन्तु दृष्टिः तीक्ष्णा भवतु कः प्रयोगे प्रयुक्तः अस्ति कः प्रयोगे आत्मप्रयोगं कुर्वन् अस्ति कः मौनेन शयनं कुर्वन् अस्ति इति तीक्ष्णदृष्टिः भवेत् बालाः स्वतन्त्राः तु भवन्तु बालाः स्वतन्त्ररूपेण प्रयोगं तु कुर्वन्तु परन्तु मन्ये ते जानन्तु यत् शिक्षकः अस्मान् त्यक्तवान् अस्ति ते जानन्तु परन्तु भवतां पक्षतः तीक्ष्णदृष्टिः सर्वत्र भवेत् वस्तुतः कः प्रयोगं कुर्वन् अस्ति कः प्रयोगं न कुर्वन् अस्ति तत्र शिक्षकदृष्टिः पूर्णरूपेण आवश्यकी एवं प्रकारेण यदि भवन्तः प्रतिबिन्दूनां स्पर्शनं करिष्यन्ति तर्हि निश्चयेन छात्रेषु विकासः भविष्यति निश्चयेन
यथा अत्र कश्चन अस्ति यत् सः कः इति बिन्दुमधिकृत्य त्रयाणां प्रयोगं कर्तुं शक्नोति? अस्ति कश्चन? सः कः, यथा अस्माकं चर्चा अत्र जाता, तो सः कः इति बिन्दुम् अधिकृत्य अस्ति कश्चन? आगच्छतु।